शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतम् विघ्नम् निघ्नन्ति सततम् विष्वक्सेनम् तमाश्रये। व्यासम् वसिष्ठनप्तारम् शक्तेः पौत्रमकल्मषम् पराशरात्मजम् वन्दे शुकतातम् तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पापनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत। युधिष्ठिर उवाच। किमेकम् दैवतम् लोके किं वाप्येकम् परायणम् स्तुवन्तः कम् कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणाम् भवतः परमो मतः किं जपन्मुच्यते चतुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच। जगत्प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च। अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन्नित्यम् सर्वदुःखादिको भवेत्। ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणाम् धर्मोऽधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षम् स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणाम् पवित्रं यो मङ्गलानाम् च मङ्गलम् दैवतं देवतानाम् च भूतानाम् यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयावहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशोद्भवो बीजं शक्तिर्देवकिनन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकीनन्दनसृष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः। शङ्खबृन्नन्दकी चक्रीति कीलकम् शाङ्गदन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुसुदर्शनः काल इति दिग्बन्धः। श्रीविश्वरूप इति ध्यानम्। श्रीमहाविष्णुः प्रीत्यर्थे सहस्रनाम जपे विनियोगः। ध्यानम् क्षीरोदन्वप्रदेशे शुचिमणिविलसत्सैकतैर्मौक्तिकानाम् मालाक्लृप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरिविरचितैर्मुक्तपीयूषवर्षैः आनन्देनः पुरीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासाश्रोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगोभोविगन्धर्वदैत्यैः चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायराक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। नमः समस्तभूतानामादिभूताय भूते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं सदसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुजश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतभृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्येता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थाणुर्भूतातिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भूः शम्भुरादित्यः पुष्कराक्षो महासनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्पृष्टास्तविष्ठस्तविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रदर्धनः प्रभूतस्त्रिकबुद्धाम पवित्रम् मङ्गलम् परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अमः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाजनच्युतः वृषाकपिरमेयात्मा सर्वयोगविनश्रुतः वसुर्वसुमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिःश्रुतिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्योहश्चतुर्दंष्ट्रश्चतुर्भुजः द्वाजिष्णुर्भोजनम् भोक्ता सखिष्णुर्जगदादिदः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः श्रुतिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुश्रीमानमेयात्मा महाद्विधिक् महेश्वासो महीभर्ता श्रीनिवासः गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदापतिः। मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमां स्थिरः अदो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो रामः सत्यः सत्यपराक्रमः निमिषो निमिषः सग्वी वाचस्पतिरुतारथीः अग्रणीर्ग्रामणे श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टगच्छुतिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धितः सिद्धिसाधनः वृषाली वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्णः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्द्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधम् जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावलो नरः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिरुद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रचिदनन्दजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नवुषो वृषः क्रोधः क्रोधकर्ता विश्वभावर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासमानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो भरतो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणसारः शूरः शौरिर्जनेश्वरः अनुकूलः सदावर्तः पत्नी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्द्विरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो अगर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमितासनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानजो ध्रुवः परर्धिः परमस्पष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थापनस्थानः प्रमाणम् वीरमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्भिन्नस्तविष्टो भूर्धर्मयोगो महामखः नक्षत्रनेमि नक्षत्रे क्षमः क्षामः समीहनः यज्ञयुज्यो महेज्यश्चक्रतुः सक्रम् सदाम् गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुमदः सुहृद मनोहरो जिरक्रोधो वीरबाहुर्विधारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मबुद्धर्मधर्मी सरसक्षरमक्षरम्। अविज्ञातासवश्यांशुर्विधाता कृतलक्षणः। गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोक्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमगोमृतपः सोमः पुरुजित्पुरुषत्तमः। विनयोजयः सत्यसन्धो दाशार्णस्वात्वताम् पतिः। जीवो विनयिता साक्षे मुकुन्दो मितविक्रमः। अम्भोनिधिरनन्दात्मा महोदधिशयोऽन्तकः। अजो महार्धस्वाभाव्योदितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत्। महावराहो गोविन्दः सुषेणः कनकाङ्गदी। गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। वेधास्वाङ्गोजिनः कृष्णो दृढः सङ्कर्षणोऽच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः। भगवान् भगवानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः सकृष्टर्गतिसत्तमः। सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः। दिवस्पृक् सर्वद्रव्यासो वाचस्पतिर्योनिजः। त्रिसामासामगः साम निर्वाणम् भेषजम् भिषग्। सन्न्यासगक्षमः निष्ठा शान्तिः परायणम्। शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्त्ये निवर्तात्मा संक्षेप्ता क्षेमगच्छिवः। श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमदाम्बरः। श्रीधः श्रीश श्रीनिवास श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः। स्वक्षः स्वङ्गः सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः। उदीर्णः सर्वतश्चक्षुरणीशः शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः। कालनेमिनिहावीरः शौरिः शूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः। कामदेवः कामपालः कामीकान्तः कृतागमः। अनिर्देश्य वपुर्विष्णुर्वीरो नन्दो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मो ब्रह्म ब्रह्मविवर्धनः। ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महाहविः। सव्यस्तवः प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः। पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमनाहविः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतावासो वासुदेवः सर्वासु निलयो नलः। दर्पः दर्पदो दत्तो दुर्धरोधापराजिनः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः। एको नैकः समः किं यत्तत्पदमनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गली। वीरः विषमः शून्यो घृताशीरचलश्चरः। अमानीमानदो मान्यो लोकस्वामी कृतोऽवधिः। सुमेधामेधो सत्यमेधाधरः। तेजो वृषोऽद्युतितरः सर्वशस्त्रभृताम्बरः। प्रग्रहो निग्रहो व्यग्रो नैव शृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाजसरशृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः। महाह्रदो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः। अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। यज्ञो दोदुम्बरोऽश्वत्थश्चाणोरान्धनिषूदनः। सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः। अमोर्निरगोचिन्त्यो भयकृद्भयनाशनः। अणुर्बृहत्रिशस्तूलो गुणभिर्निर्गुणो महान्। अधृतस्वधृतस्वास्यः प्राग्वंशो वंशवर्धनः। भारभृद्गतितो योगी योगीशः सर्वकामदः। आश्रमश्रमणः क्षामः सुवर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः। अभिप्रायः प्रियारोहः प्रियकृत्प्रीतिवर्धनः। विहाय समतिर्ज्योतिः सुरुचिर्हुतभुक्तिमुः। रविर्विरोचनः सूर्यः सविता रविरोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजो गृहः। अनिर्भिन्नः सदा वशी लोकाधिष्ठानमद्भुतः। सनात् सनातनः कपिलः कपिलव्ययः। स्वस्तिनः स्वस्तिनः स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्योर्जुतशासनः। शब्दादितः शब्दशकः शिशिरः शर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः। विद्वत्तमो वीतभयः पुण्यः श्रवणकीर्तनः। उत्तारणो दुष्कृतिवा पुण्यो दुःस्वप्रनाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तश्रीर्जमन्युर्भयापहः। चतुरश्लोकवीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः। जननो जनजन्मादिर्भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पहासः प्रजाकरः। ऊर्ध्वगः सर्वदाचारः प्राणदः प्रणवः प्रणः। प्रमाणम् प्राणनिलयः प्राणभृत् प्राणजीवनः। तत्त्वम् तत्त्वविधेयात्मा जन्म मृत्युजरादिकः। भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृत् यज्ञकृत्यज्ञी यज्ञभुक् यज्ञसाधनः। यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नादयेव च। आत्मयोनिस्वयञ्जातो वैखानः सामगायनः। देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः। शङ्खवृन्नन्दकी चक्री शाङ्गधन्वागदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। सर्वप्रहरणायुधवो नम इति। वनमाली गगेशार्गी शङ्खी चक्री च नन्दकी। श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गगेशार्गी शङ्खी चक्री च नन्दकी। श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गगेशार्गी शङ्खी चक्री च नन्दकी। श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वासुदेवोऽभिरक्षत्वोन्नम इति। इतीदं कीर्तनेयस्य केशवस्य महात्मनः। नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम्। य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत्। नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। वेदान्तवो ब्राह्मणस्य क्षत्रियो भवेत्। वैश्योधनसमृद्धस्याच्छूद्रः सुखमाप्नुयात्। धर्मार्थे प्राप्नुयात् धर्ममर्थार्थे चार्थमाप्नुयात्। कामानवाप्नुयात् कामी प्रजार्थे चाप्नुयात् प्रजाम्। भक्तिमान्यसोत्थाय शुचिस्तद्गतमानसः। सहस्रं वासुदेवस्य नाम्नामेतत्प्रकीर्तयेत्। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। भवत्यरोगो द्युतिमान् महरोपगुणान्वितः। रोगार्तो मुच्यते रोगाद्बद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः। दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम्। स्तुवन्नाम सहस्रेण नित्यम् भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः। सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेव भक्तानामशुभम् विद्यते क्वचित्। जन्म मृत्युजराव्याधिभयम् नैवोपजायते। इमम् सर्वमधीयानः श्रद्धा भक्तिसमन्वितः। युज्येदात्मसुभक्षान्तिः श्रीधृतिस्मृतिकीर्तिभिः। न क्रोधो न च मात्सर्यम् न लोभो नाशुभामतिः। भवन्ति कृतपुण्यानाम् भक्तानाम् पुरुषोत्तमे। यौ स चन्द्रार्कनक्षत्रम् खं दिशो भूर्महोदधिः। वासुदेवस्य वीर्येण विधृतानि महात्मनः। ससुरासुरगन्धर्वम् सयक्षो नगराक्षसम्। जगद्वशे वर्तते तम् कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धिः सत्त्वम् तेजो बलम् धृतिः। वासुदेवात्मकान्याहो क्षेत्रम् क्षेत्रज्ञ एव च। सर्वागमानामाचारः प्रथमम् परिकल्पते। आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः। जङ्घमाजङ्घमञ्चेदम् जगन्नारायणोद्भवम्। योगो ज्ञानम् तथा साङ्ख्यम् विद्या शिल्पादिकर्म च। वेदाः शास्त्राणि विज्ञानमेतत् सर्वम् जनार्दनात्। एको विष्णुर्महद्भूतम् पृथग्भूतान्यनेकशः। त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः। इमम् सर्वम् भगवतो विष्णोर्व्यासेन कीर्तितम्। पठेद्ययिच्छेत् पुरुषः श्रेयः प्राप्तुम् सुखानि च। विश्वेश्वरमजम् देवम् जगतः प्रभुमव्ययम्। भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम्। न ते यान्ति पराभवों नम इति। अर्जुन उवाच। पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम। भक्तानामनुरक्तानाम् त्राता भव जनार्दन। श्रीभगवानुवाच। यो माम् नाम सहस्रेण स्तोतुमिच्छति पाण्डव। शोकमेकेन श्लोकेन स्तुत एव न संशयः। स्तुत एव न संशय ओं नम इति। व्यास उवाच। वासनाद्वासुदेवस्य वासिनम् भुवनत्रयम्। सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु ते ओं नम इति। पार्वत्युवाच। केनोपायेन लघुना विष्णोर्नाम सहस्रकम्। पठ्यते पण्डितैर्नित्यम् श्रोतुमिच्छाम्यहम् प्रभो। ईश्वर उवाच। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यम् राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यम् राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यम् राम नाम वरानने। श्रीराम नाम वरानन ओं नम इति। ब्रह्मोवाच। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे। सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सहस्रकोटियुगधारिण ओं नम इति। सञ्जय उवाच। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः। तत्र श्रीर्विजयो भूतिर्ध्रुवानेतिर्मतिर्मम। श्रीभगवानुवाच। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते। तेषाम् नित्याभियुक्तानाम् योगक्षेमम् वहाम्यहम्। परित्राणाय साधूनाम् विनाशाय च दुष्कृताम्। धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ता विषण्णाश्चिराश्च लीलाः घोरेषु द्रव्यादिषु वर्तमानाः। सङ्कीर्तनारायण शब्दमात्रम् विमुक्तदुःखाः सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात्। करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ॐ।